जय श्री कृष्णा। राधे राधे। आपके अपने लॉर्ड कृष्ण भजन चैनल पर आप सभी का स्वागत है। आज हम श्री गोपाल सहस्त्रनाम स्तोत्र लेकर प्रस्तुत हुए हैं। श्री गोपाल सहस्त्रनाम का पाठ एकमात्र ऐसा पाठ है जिसे करने से जातक भयंकर से भयंकर रोग से, हर प्रकार के कर्ज से, हर प्रकार की चिंता अवसाद आदि से मुक्ति पा सकता है। गोपाल सहस्त्र नाम का पाठ अद्भुत परिणाम देने वाला है। धन की समस्या अर्थात गरीबी से ग्रसित व्यक्ति इसका पाठ करने से धन वैभव का अधिकारी बनता है। भगवान श्री कृष्ण का गोपाल नाम बहुत ही अद्भुत, चमत्कारी एवं फल प्रदान करने वाला है। इसलिए भगवान श्री कृष्ण के गोपाल नाम को लेकर ही हमारे ऋषि मुनियों द्वारा हजार नाम से स्तुति की गई है। तो चलिए शुरू करते हैं श्री गोपाल सहस्त्रनाम स्तोत्र। अथ ध्यानम। कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिम् इन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरम् गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घाव्रतं गोविन्दं कल्वेणुवादनपरं दिव्याङ्गभूषं भजे इति ध्यानम्। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्य भीमः कुहु भर्ता हर्ता वाराह मूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः दुर्वासः कपिलो भौमः सिन्धुसारङ्गसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूर्वकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्य भञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दमर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बालारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामाश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्तप्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भो षट्पदः राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृन्दापतिः कोशनिधिर्कोकशोक विनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डको दण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः
कोलाहलो हलिहाली हेली हलधर प्रियः राधा मुखाब्ज मार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रौहिणेयो जरासन्धवधो अमलः नागो नवाम्भो विरुधो वीरः वरदो बली गोपथो विजयी विद्वान् शिपीविष्टः सनातनः परशुराम वचो ग्राही वरग्राही श्रगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावास तत्त्वज्ञो हुताशन वरप्रदः यमुनवेग संहारी नीलाम्बरधरः प्रभु विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखनी महामानी दामबद्धाः व्यैषमी भक्तानुकारी भगवान् केशवो चलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमलाकमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधो अमरः माधवो मधुआ माध्वी माध्वीको माधवो मधुः मुञ्जाटवी गाहमानो धेनुकारिर्धरात्मजः वंशीवट्बिहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्तकथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्ज मधुव्रतः गोपीरञ्जन दैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुहः कामः कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदीपवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालन्धर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावहनिश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथोऽवरोधकः
प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो अमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखः श्रीधः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तमैषु प्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुर्नाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बुकुष्ठविनाशनः रुक्मणीहरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः श्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभः शास्ता प्रशस्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृतिः म्लेक्षः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोब्धीर्कूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भावि भयापहः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी यामविधायकः वंसुली पांसुली पांसु पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिप्रभु मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारी निहन्ता च सुधा सिन्धुर्विधुदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवा प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः
भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कालाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शाङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः सौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः सकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंघातः पूतनारिर्नृकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचरित्रकीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनाश्चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो बर्हिबर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमालाम्बराश्रयः सुकपोलयुगः सुभ्रूयुगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम् सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्यभीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्ष्मणा समुपासितः सुधाकरकुले जातो अनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासुरसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः
कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्रः इन्द्रावर्जो वामनो बलिबन्धनः गजेन्द्रवर्धः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याहत्फलैश्वर्यसम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमायासमन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्ना मार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको अव्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिकाप्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनाव्रतो अनन्तो वृन्दावन समाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताघौघनिकृन्तनः अपार करुणा सिन्धुर्भगवान् भक्ततत्परः इति श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे गोपाल सहस्त्रनाम स्तोत्रम संपूर्णम। जय श्री कृष्ण। राधे राधे। जय श्रीमन्नारायण।